इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। सर्वकारः लोकसभायां राहुल गान्धिनं विरुध्य केन्द्रीयाय व्यय प्रपत्रम् अधिकृत्य चर्चावधौ उदीरितान् मिथ्यारोपान् विरुध्य प्रिविलेज नोटिस इति सञ्चेतनां प्रख्यापयिष्यति। संसदः द्वयोः सदनयोः केन्द्रीयाय व्यय प्रपत्रे चर्चा अभवत्। एलजेपी इति दलस्य अरुण भारती इत्येषः प्रपत्रं दूरगामिनं प्रख्यापयन् अकथयत् यत् 47-द्विसहस्रतमाब्दपर्यन्तम् अनेन विकसितभारतस्य आधारः प्रतिष्ठापयिष्यते। निर्वाचनायोगः अस्य मासस्य 21 दिनाङ्के गोवा निर्वाचनस्य अन्तिमसूचीं प्रकाशयिष्यति। इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू अद्य वाशिंग्टन नगरे अमेरिकायाः राष्ट्रपतिना डोनाल्ड ट्रम्पेन सह मेलनं विधास्यति। अपि च आईसीसी क्रिकेट विश्वचषक स्पर्धायाम् ऑस्ट्रेलिया दलेन आयरलैंड दलस्य सम्मुखे 83 धावनाङ्कानां लक्ष्यं स्थापितम्। इतः पूर्वं दक्षिणाफ्रीका दलेन अहमदाबाद नगरे सुपर ओवर इत्यस्मिन् अफगानिस्तान दलं पराजितम्। अथ वार्ताः विस्तरेण। भाजपेति दलम् अद्य प्रधानमन्त्रिणं नरेन्द्रमोदिनं विरुध्य प्रख्यापितान् मिथ्यारोपान् अधिकृत्य कांग्रेस दलस्य नेता राहुल गान्धी इत्यस्य आलोचनाम् अकरोत्। नवदिल्ल्यां वार्ताहरान् सम्बोधयन् भाजपा दलस्य राष्ट्रिय प्रवक्ता सुधांशु त्रिवेदी इत्यसौ राहुल गान्धिनः अमर्यादित भाषणस्य आलोचनां कुर्वन् अकथयत् यत् तस्य कुराजनीत्याचरणेन संसदः गरिमामयी प्रतिष्ठा निम्नस्तरे गतास्ति। सः पुनः अकथयत् यत् संसदः पीठेन तस्मै सञ्चेतनापि दत्ता, परं तदापि सः मिथ्यारोपान् अपशब्दान् च प्रख्यापयत्। सर्वकारः लोकसभायां राहुल गान्धिनं विरुध्य केन्द्रीयाय व्यय प्रपत्रम् अधिकृत्य चर्चावधौ उदीरितान् मिथ्यारोपान् विरुध्य प्रिविलेज नोटिस इति सञ्चेतनां प्रख्यापयिष्यति। लोकसभायाम् आगामि सत्रस्य बजट इति आयव्यय प्रपत्रम् अधिकृत्य पुनः चर्चा समारब्धा। अवधेयं यत् केन्द्रीय वित्त मन्त्री निर्मला सीतारामन वर्या अस्य मासस्य प्रथमे दिनाङ्के संसदि केन्द्रीय आयव्यय प्रपत्रम् उपस्थापितवती। चर्चायां भागं स्वीकृत्य एलजेपी इति दलस्य अरुण भारती इत्यनेन केन्द्रीय आयव्यय प्रपत्रं राष्ट्रविकासरूपेण वर्णितम्। सः अकथयत् यत् एतत् आयव्यय प्रपत्रं 47-द्विसहस्रतमाब्दपर्यन्तं विकसितभारतस्य लक्ष्यं साधयितुम् आधारस्तम्भं प्रतिष्ठापयिष्यति। आम आदमी पार्टी इति दलस्य सांसदः डॉक्टर राजकुमार चब्बेवालः आरोपितवान् यत् देशस्य जनानां कृते केन्द्रीय आयव्यय प्रपत्रे किमपि सुदृढं नास्ति। सः अवदत् यत् राष्ट्रिय स्वास्थ्याभियानम् इत्यस्य कृते देयराशिः अस्मिन् आयव्यय प्रपत्रे न्यूनीकृतास्ति। बीजेपी इति दलस्य सुधीर गुप्ता इत्येषः केन्द्रीय आयव्यय प्रपत्रस्य प्रशंसां कुर्वन् एतद् आयव्यय प्रपत्रं 47-द्विसहस्रतमाब्दपर्यन्तं विकसितभारतस्य निर्माणाय सङ्कल्परूपेण प्रत्यपादयत्। लोकसभायां विपक्षस्य नेता राहुल गान्धी अवदत् यत् केन्द्रीय आयव्यय प्रपत्रे किमपि सुदृढं नास्ति। सः अवदत् यत् आयव्यय प्रपत्रम् आर्टिफिशियल इंटेलिजेंस इति विषये केन्द्रितम् अस्ति, तथा च आईटी क्षेत्रेषु अभियान्त्रिक्याः क्षेत्रेषु च अनेन बहवः उद्योगाः बाधिताः भविष्यन्ति। संसदीय कार्यमन्त्री किरेन रिजिजुः इत्यसौ लोकसभायाम् आरोपं प्रख्यापितवान् यत् विपक्ष नेतृणां राहुल गान्धिना राष्ट्रिय सुरक्षा विषयस्य प्रयोगः सभायां राजनैतिकोपकरणरूपेण कृतः अस्ति। सः अवदत् यत् राष्ट्रिय सुरक्षा देशस्य कृते अत्यन्तं महत्वपूर्णः विषयः अस्ति। सहैव सः गान्धिवर्यं प्रार्थयत् यत् राजनैतिकलाभार्थम् एतादृशान् विषयान् न उत्थापयेत्। लोकसभायाः अध्यक्षस्य निष्कासनविषयिक सूचनायाः विषये टिप्पणीं कुर्वन् श्री रिजिजुः अवदत् यत् एतादृशानां विषयाणां निराकरणार्थं सभायां सुस्थापिताः नियमाः प्रक्रियाः च सन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। निर्वाचनायोगेन अद्य उक्तं यत् मतदातृसूच्यां वर्तमानस्य विशेष गहन संशोधनस्य SIR इत्यस्य अंशरूपेण गोवाराज्यस्य अन्तिम मतदातृसूच्याः प्रसारणम् अस्य मासस्य 21 दिनाङ्के भविष्यति। राज्यस्य मुख्य निर्वाचनाधिकारिणम् उद्दिश्य लिखिते पत्रे आयोगेन गोवाराज्ये मतदातृसूच्यां विशेष गहन संशोधनम् अनुमोदितम्, यस्य अर्हता दिनाङ्कः अस्यैव वर्षस्य जनवरी 1 दिनाङ्कः आसीत्। केन्द्रीय ग्रामीण विकास कृषि कृषक कल्याण मन्त्री शिवराज सिंह चौहानः अद्य केन्द्रीय आय व्यय प्रपत्रम् ऐतिहासिकं भविष्योन्मुखं च इति अवोचत्, येन राष्ट्रस्य पूर्वोत्तर क्षेत्रस्य च कृते महत्वपूर्णं परिवर्तनम् आनीयते। अद्य गुवाहाटीनगरे प्रसारमाध्यमैः सह वार्तालापं कुर्वन् केन्द्रीयमन्त्री अवदत् यत् केन्द्रीय आय व्यय प्रपत्रे असमराज्यं सम्पूर्णं पूर्वोत्तरं च प्रमुख विकासतन्त्र परिवर्तयितुम् अप्रतिमं वित्त प्रबन्धनं कृतमस्ति। रेलमन्त्री अश्विनी वैष्णवः अवदत् यत् 26,2027-2028 केन्द्रीय आय व्ययके पश्चिमबंगालस्य कृते 75,214 कोटिरूप्यकाणां बृहत् रेल आय व्ययकस्य अंशस्य प्रबन्धनं कृतमस्ति। सः अवदत् यत् नवोत्तर 2000तः 14,200 वर्षपर्यन्तं UPA इति दलस्य शासनकाले राज्यस्य रेल व्ययः केवलं 43,000 कोटिरूप्यकाणि एव आसीत्। लोकसभायां प्रश्नकाले उत्तरं प्रदत्तता श्री वैष्णवेन सूचितं यत् पश्चिमबंगप्रदेशे रेल परियोजनानां कृते प्रायः 4,500 हेक्टेयर मितायाः भूमेः आवश्यकता अस्ति, यासु अद्यावधि केवलं 27% यावत् एव भूमिः अधिगृहीता अस्ति। महाराष्ट्रस्य विषये मन्त्रिणा उक्तं यत् रेल मार्गाणां विकासकार्याणि व्यापकरूपेण द्रुतगत्या च प्रचलन्ति, तथा च सम्प्रति राज्ये 50,000 कोटिरूप्यकाणां रेल परियोजनायाः कार्याणि प्रचलन्ति। महाराष्ट्र के लिए प्रधानमंत्री जी ने 23,926 करोड़ रुपए का बजट रेलवे का इस वर्ष के लिए आवंटन किया है, जो कि यूपीए सरकार के समय में मात्र 1,100 करोड़ रुपए का बजट मिलता था। और भी महाराष्ट्र में कई स्टेशन के कैपेसिटी को 2 गुना करने का काम अभी चल रहा है। उपराष्ट्रपतिः CP राधाकृष्णन्, प्रधानमन्त्री नरेन्द्र मोदी, गृहमन्त्री अमित शाहः, लोकसभाध्यक्षः ओम बिरला वर्यः च पण्डित दीनदयाल उपाध्याय वर्यस्य पुण्यतिथ्यावसरे श्रद्धाकुसुमानि समर्पितवन्तः। सामाजिकान्तर्जालीये पटले लिखिते सन्देशे उपराष्ट्रपतिः पण्डित दीनदयाल उपाध्याय वर्यं दूरदर्शी चिन्तकः, राष्ट्रनिर्माता चेति उक्तवान्, येन समाजसेवायै स्वस्य जीवनं समर्पितम्। अस्मिन् एव क्रमे सामाजिकान्तर्जालीये पटले लिखिते सन्देशे प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् पण्डित दीनदयाल उपाध्याय वर्यस्य सिद्धान्ताः, विचाराः च मूल्येषु निहितानि सन्ति। दिल्ली उच्च न्यायालयेन अद्य राष्ट्रिय राजधान्यां लुप्तानां जनानां प्रकरणे सार्वजनिक हित याचिकायां दिल्ली आरक्षकाणां कृते सञ्चेतना प्रसारितास्ति। संक्षिप्त विचारणावधौ दिल्ली न्यायालयः अवदत् यत् दिल्लीनगरे लुप्तानां जनानां विषये अधुनापि प्रसारमाध्यमेषु भिन्नं भिन्नं वार्ताः प्रचलन्ति, अपि च अधिकारिणां प्रतिक्रियां प्राप्य तथ्यात्मक स्थितिं परीक्षितुं च उक्तवान्। दिल्ली उच्च न्यायालये PIL इत्यस्मिन् पुनः विचारं फरवरी मासस्य 18 दिनाङ्के भविष्यति। इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू अद्य वाशिंग्टन नगरे अमेरिकायाः राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन सह मेलनं विधास्यति। हॉकी इति क्रीडायां भारतम् अद्य सायंकाले राउरकेला नगरस्य बिरसा मुण्डा अन्ताराष्ट्रिय हॉकी क्रीडाङ्गणे FIH प्रो लीग इत्यभियाने बेल्जियम देशस्य विरुद्धं क्रीडिष्यति। पुरुषाणां ICC 20x20 क्रिकेट विश्वचषक स्पर्धायां ऑस्ट्रेलिया आयरलैंड दलयोः मध्ये क्रीडा प्रचलति। ऑस्ट्रेलिया दलेन आयरलैंड दलस्य सम्मुखे 83,100 धावनाङ्कानां लक्ष्यं स्थापितम्। इतः पूर्वं दक्षिणाफ्रिका दलेन अहमदाबाद नगरे सुपर ओवर इत्यस्मिन् अफगानिस्तान दलं पराजितम्। इति वार्ताः।